मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययं रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिनामग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। भक्त्या हनुमतः स्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात्। जानिनामग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययं रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययं रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिनामग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। भक्त्या हनुमतः स्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात्। जानिनामग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययं रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिनामग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्।
मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। भक्त्या हनुमतः स्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात्। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। भक्त्या हनुमतः स्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात्। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवना
मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। भक्त्या हनुमतः स्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात्। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। भक्त्या हनुमतः स्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात्। जानिना अग्रगण्यं तं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्। अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा। जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम्।
बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम् अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम् भक्त्या हनुमतस्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात् ज्ञानिना अग्रगण्यं च तं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम् अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा ज्ञानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम् भक्त्या हनुमतस्मृत्या सर्वसिद्धिर्भविष्यति न रोगो न भयं तस्य रामनामानुचिन्तनात् जानिना अग्रगण्यं त्वं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम् अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा अञ्जनानन्दनं वीरं जनकीशोकनाशनं कपीशमक्षहन्तारं वन्दे
कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा जानिना अग्रगण्यं तं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजं वञ्जनानन्दनं वीरं जनकीशोकनाशनम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा ज्ञानिना अग्रगण्यं तं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यमच्च नमामि पवनात्मजम् भक्त्या हनुमतस्मृत्या सर्वसिद्धिर्भविष्यति नरोगो नाभयं तस्य भक्त्या हनुमतस्मृत्या सर्वसिद्धिर्भविष्यति नरोगो नाभयं तस्य रामनामारुचिन्तनान् ज्ञानिना अग्रगण्यं च तं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यं च नमामि पवनात्मजम् वञ्जनानन्दनं वीरं जनकीशोकनाशनम् कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् महावीरं महाधैर्यं भक्तरक्षकमव्ययम् रामपादाम्बुजध्यानं वन्दे हनुमतं सदा ज्ञानिना अग्रगण्यं तं बलिनां बलवत्तरं वाग्विदां वाच्यवाच्यमच्च Please subscribe my channel.